नीलाचलनिवासाय नित्याय परमात्मने बलभद्रसुभद्राभ्यां जगन्नाथाय ते नमः। सर्वेभ्यो नमो नमः। मम नाम प्रगतिप्रियदर्शिनी प्रधान। अहं केन्द्रीयसंस्कृतविश्वविद्यालयस्य श्रीमहाराजा रणवीरसिंह परिसरस्य शिक्षाशास्त्रे विद्याशाखायाः द्वितीयवर्षस्य छात्रा अध्यापिका अस्मि। मम अनुक्रमाङ्कः 91। अद्य मम विषयमस्ति समावेशित्मकविद्यालयस्य सम्प्रदायसंशोधनानि उपलब्धता च। समावेशित्मकशिक्षा सा शिक्षा यत्र सामान्यविद्यालयेषु सर्वे अपि छात्राः सामान्य असमर्थाः च परस्परः सहयोगेन मिलित्वा अध्ययनं कुर्वन्ति। समावेशितशिक्षायाः प्रकाशेऽस्मिन् संकुचितार्थे असमर्थानां सामान्यविद्यालयेषु भेदभावं विना प्रदानं। व्यापकार्थे शिक्षाक्षेत्रान् वञ्चितानां सर्वेषां बालानां शिक्षाक्षेत्रे समावेशः अन्तर्भवति। यथा अनेयाः अनुसूचितजातिजनजातीनां बालाः इत्यादयः। समावेशित्मकविद्यालयः नाम कश्चन विद्यालयः पृथक् न वर्तते, परन्तु यस्मिन् विद्यालये जातिलिङ्गसमर्थादिभेदभावं विना सर्वेभ्यः शिक्षायाः समानावसरः कल्प्यते। छात्राणां वैयक्तिक आवश्यकतानुसारं शिक्षणाधिगमं परिवेशे प्रक्रियाणां च परिवर्तनम् आनीय वैयक्तिक अवधानपूर्वकं शिक्षा प्रदीयते। सः विद्यालयः समावेशितविद्यालयः इति वक्तुं शक्यते। लक्षणानि: समावेशितविद्यालये सर्वे अपि छात्राः पठितुं समानावसराः प्राप्नुवन्ति। समावेशितविद्यालयस्य भवति कक्षाप्रकोष्ठे, ग्रन्थालये, शौचालये च गमनागमनस्य भौतिकविरोधाः न भवन्ति। समावेशितविद्यालयः विशिष्ट आवश्यकतायुक्तछात्राणां शैक्षिक आवश्यकतानाम् अभिज्ञानस्य प्रक्रिया भवति। विशिष्टछात्राणाम् आवश्यकतानुसारं शिक्षणप्रक्रियायाः मूल्याङ्कनप्रक्रियाश्च नवीकरणं क्रियते। विद्यालये कार्यरत अध्यापकः, प्रशासकः, अभिभावकः च विशिष्टछात्रेभ्यः सहायकसेवां प्रदत्ते तत्पराः भवन्ति। संशोधनानि: समावेशिताः विविध आवश्यकतायुक्तबालानां शिक्षणे विविधानि संशोधनानि उपकरणानि अपेक्ष्यते। तदर्थं विद्यालये प्रशिक्षित विशिष्ट अध्यापकस्य अध्ययने कश्चन संशोधनप्रकोष्ठः भवति।